नमस्ते प्रियप्रेक्षकाः। अत्र श्रीवेदव्यासेन विरचितायाः श्रीमद्भगवद्गीतायाः ध्यानयोगमिति षष्ठतम अध्यायः समुद्धृतः 19विंशतितमश्लोकः अहमत्र पठामि। सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। अथ श्लोकस्य पदच्छेदः। सर्वभूतस्थम् आत्मानं सर्वभूतानि च आत्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शनः। अथ श्लोकस्य अन्वयः। योगयुक्तात्मा सर्वत्र समदर्शनः आत्मानं सर्वभूतस्थं सर्वभूतानि आत्मनि च ईक्षते। अथ श्लोकस्य सारांशः। स्वचित्तम् आत्मनि युज्यन् योगी सर्वं ब्रह्ममयमिति तत्त्वं विजानन् स्वात्मानं सर्वचराचरेषु सर्वचराचरन् आत्मनि एव पश्यति। इति श्लोकस्य सारांशः।